दृढव्रतः त्रिविक्रमः पुनरपि वृक्षस्य समीपं गतवान्। वृक्षात् शवम् अवतार्य स्कन्धे संस्थाप्य यथापूर्वं श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, एतस्मिन् गाढान्धकारे किमर्थं वृथा परिश्राम्यति भवान्? केनचित् दुष्टेन वञ्चमानः तु नास्ति खलु भवान्? लोके दुष्टजनानां, लुण्ठकानां, नयवञ्चकानां वा अभावः नास्ति। अनिवार्यपरिस्थितौ विवेकिभिः यदा तैः सह व्यवहरणीयं भवति तदा तैः जागरूकता आश्रयणीया, अन्यथा तेषां मधुरवचनेन व्यामुग्धाः सन्तः ते वञ्चिताः भवेयुः। अत्र पुरुष-महिला-भेदः तु नास्ति। उदाहरणार्थं गन्धर्वेण वञ्चितायाः मृणालिनी नाम्न्याः राजकुमार्याः कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। कदाचित् मणिकण्ठनाम्नः गन्धर्वस्य इच्छा उत्पन्ना यत् भूलोकः द्रष्टव्यः इति। अतः सः चन्द्रिकामय्यां रात्रौ आकाशे वहन् भूलोकम् आगतवान्। तस्मिन् समये वैदेह्याः युवराज्ञी मृणालिनी प्रासादस्य समीपे स्थिते उद्याने सखीभिः सह विहरति स्म। तस्याः सौन्दर्यं दृष्ट्वा मणिकण्ठः आश्चर्यचकितः जातः। ततः पूर्वं सः गन्धर्वलोके अपि तादृशीं सौन्दर्यवतीं न दृष्टवान् आसीत्। युवराज्ञा सह सम्भाषणीयम् इति इच्छा मणिकण्ठे उत्पन्ना। अतः सः आकाशात् उद्याने अवतीर्य तस्याः पुरतः आगत्य, हे अनुपमसौन्दर्यवती, भवती का? इति पृष्टवान्। मृणालिनी तं दृष्ट्वा आश्चर्येण, अहम् एतस्याः वैदेह्याः युवराज्ञी मृणालिनी। अस्य उद्यानस्य विशेषरक्षणव्यवस्था अस्ति। एकापि पीलिका अपि अन्तः आगन्तुं न शक्नोति। तथापि भवान् कथम् अन्तः आगतवान्? इति पृष्टवती। अहं गन्धर्वः, मणिकण्ठः इति मम नाम। आकाशे विहरणसमये भवत्याः सौन्दर्यं दृष्ट्वा अहम् अत्र अवतीर्णवान् इति उक्तवान् मणिकण्ठः। तत् उत्तरं श्रुत्वा युवराज्ञी भयेन सर्वत्र पश्यन्ती, अनुक्षणं भवान् इतः गच्छतु, अन्यथा भटाः भवन्तं दृष्ट्वा बध्नन्ति इति उक्तवती। गन्धर्वस्य मम असाधारणशक्तिं भवती न जानाति इत्युक्त्वा मणिकण्ठः वायौ हस्तं चालितवान्। तदा युवराज्ञ्याः सख्यः भटाः च प्रज्ञाहीनाः अभवन्। एतत् दृष्ट्वा अत्यद्भुतम् इति हसन्ती उक्तवती युवराज्ञी। तत् वचनं श्रुत्वा गन्धर्वः सन्तोषेण, सुन्दरी, झटिति एवं पृच्छन् अस्मि इति कुपिता मा भवतु। भवती परिणीतव्या इति इच्छां गोपयितुम् अशक्तः अस्मि अहम् इति उक्तवान्। मृणालिनी सकृत् तं परीक्षादृष्ट्या दृष्ट्वा शिरः अवनमय्य, मम पिता मम विवाहार्थं बहुभ्यः दिनेभ्यः प्रयत्नं कुर्वन् अस्ति। अनुरूपः कोऽपि मया न दृष्टः। इदानीं भवन्तम् अङ्गीकुर्वती अस्मि, परन्तु आवयोः विवाहात् पूर्वं भवता एकं कष्टसाध्यं कार्यं करणीयम् अस्ति इति उक्तवती। किं तत्? इति कुतूहलेन पृष्टवान् मणिकण्ठः। मां परिणेतुम् इच्छति प्रतिवेशिराज्यस्य राजा वीरसेनः, परन्तु तस्मिन् किञ्चिदपि अनुरागः नास्ति मम। सः मम पित्रा सह युद्धं कर्तुं सिद्धतां कुर्वन् अस्ति। तस्य सैन्यबलम् अस्माकम् अपेक्षया अधिकम् अस्ति। यदि भवान् तं जयेत् तर्हि भवन्तं हृत्पूर्वकं परिणयेयम् इति उक्तवती युवराज्ञी।
अल्पतरं कार्यम् एतत्। इदानीम् अहम् अस्माकं राजानं चित्रसेनं विषयम् उक्त्वा कार्यं संसाध्य आगमिष्यामि इत्युक्त्वा मणिकण्ठः अदृश्यः जातः। मणिकण्ठः भूलोकस्य कस्याञ्चित् कन्यायाम् अनुरक्तः अस्ति इति ज्ञात्वा गन्धर्वराजः चित्रसेनः अत्यन्तं क्रुद्धः जातः। मणिकण्ठाय घोरदण्डनं दातव्यमिति सः चिन्तयन् आसीत्। तावता तेन वास्तविकः कश्चन विषयः स्मृतः। तदीया पुत्री कान्तिमती अपि मणिकण्ठे अनुरक्ता आसीत्। मणिकण्ठः एव परिणेतव्यः इति इच्छति स्म सा। अतः चित्रसेनः मणिकण्ठम् उद्दिश्य मानवगन्धर्वयोः विवाहसम्बन्धः न युज्यते, मम पुत्र्याः अपेक्षां मा तिरस्करोतु इति बोधनं कृतवान्। परन्तु मणिकण्ठः तस्य प्रस्तावं न अङ्गीकृतवान्। युवराज्ञी मृणालिनी एव परिणेतव्या, तस्मिन् विषये पुनश्चिन्तनं सर्वथा नास्ति इति उक्तवान् सः। एतेन कुपितः चित्रसेनः, तर्हि गन्धर्वलोके इतः परं भवतः कृते स्थानं नास्ति। इतः परं भवान् भूलोके एव जीवनं करोतु। एतस्मात् क्षणात् एव भवतः मन्त्रशक्तयः निष्प्रयोजिकाः भवन्तु इति शप्तवान्। एतेन मणिकण्ठः किञ्चिदपि विचलितः न जातः। सः युवराज्ञीं द्रष्टुं भूलोकं गतवान्। वैदेह्याः राजा चन्द्रकेतुः पुत्र्याः द्वारा मणिकण्ठस्य वृत्तान्तं सर्वं ज्ञातवान्। तम् आदरेण स्वागतीकृत्य तस्य मुखात् प्रवृत्तं श्रुतवान्। मणिकण्ठः गन्धर्वराजस्य शापेन ग्रस्तः जातः इति ज्ञात्वा मृणालिनी पृष्टवती, तर्हि इदानीं भवान् कथं राजानं वीरसेनं जयति इति। यद्यपि मयि इदानीं मन्त्रशक्तिः नास्ति, तथापि भुजबलं तु अस्ति एव। भवतीं परिणेतुम् अहं प्राणान् अपि पणीकर्तुं सिद्धः अस्मि। अतः धैर्येण युद्धभूमिं गत्वा पराक्रमेण युद्धं कृत्वा वीरसेनं जेष्यामि इति उक्तवान् मणिकण्ठः आत्मविश्वासेन। अनन्तरं मासाभ्यन्तरे एव सः चन्द्रकेतोः सेनाधिपत्यं वहन् रथिकानाम् अग्रसरस्थाने स्थित्वा वीरसेनस्य दुर्गस्य उपरि आक्रमणं कृतवान्। वीरसेनः अपि महापराक्रमशाली। तयोः मध्ये घोरयुद्धं संवृत्तम्। सैनिकाः स्वस्य नायकाय पूर्णसहकारं दत्त्वा युद्धं कृतवन्तः। तस्मिन् समये वीरसेनेन क्षिप्तः कश्चन बाणः वेगेन मणिकण्ठस्य शिरसः समीपम् आगतः। किन्तु अत्रान्तरे कश्चित् सैनिकः शीघ्रम् आगत्य तस्य पुरतः स्थितवान्। बाणः तस्य सैनिकस्य भुजेन घट्टितः अभवत्। तं सैनिकं दृष्टवतः मणिकण्ठस्य मनसि एतं कुत्रापि दृष्टवान् अस्मि इति भावना आगता। एतस्मात् नितरां क्रुद्धः मणिकण्ठः तूणीरे विद्यमानान् सर्वान् बाणान् निरन्तरं प्रेरयन् वीरसेनस्य उपरि बाणानां वृष्टिमेव कृतवान्। तेषु एकः बाणः वीरसेनस्य हृदये लग्नः जातः। तेन ताडनेन सः उच्चैः क्रन्दनं कुर्वन् रथात् अधः पतितवान्। एतद्दृष्ट्वा तस्य सैनिकाः भयेन धावितवन्तः। अनुक्षणं मणिकण्ठः रथात् अवतीर्य येन तस्य प्राणाः रक्षिताः आसन् तम् अन्विष्य गतवान्। व्रणिताः सैनिकाः यत्र आसन् तत्रैव सः सैनिकः दृष्टः। तस्य शिरस्त्रं किञ्चित् वक्रम् आसीत्। तद्दृष्ट्वा तां व्यक्तिं प्रत्यभिज्ञाय मणिकण्ठः दिग्भ्रान्तः जातः। यतः गन्धर्वराजस्य पुत्री कान्तिमती एव सैनिकवेषं धृत्वा आगत्य तं रक्षितवती आसीत्। मणिकण्ठः
झटिति तस्याः योग्यशुश्रूषां कृतवान्। तस्याः प्रज्ञा आगता। कान्तिमती नेत्रे उद्घाट्य मणिकण्ठं दृष्ट्वा लज्जया नेत्रे निमीलितवती। मणिकण्ठः, किमेतत् कान्तिमती? भवतीं यः तिरस्कृतवान् तस्य कृते एतादृशः त्यागः वा? इति पृष्टवान् आश्चर्येण। तदा सा, यत्र भवान् नास्ति तस्मिन् लोके स्थातुम् अशक्ता अहम्। भवन्तं पश्यन्ती वा भूलोके जीविष्यामि इति विचिन्त्य अत्र आगता। मन्त्रशक्तिविहीनः भवान् यदा बलशालिना वीरसेनेन सह युद्धं कर्तुम् उद्युक्तः तदा भवतः हानिः भवेत् इति उद्देशेन अहं भवतः पृष्ठतः एव आसम्। मम मन्त्रशक्त्या तं जेतुम् अहम् अशक्ष्य, परन्तु स्वपराक्रमेण एव प्रियतमा लब्धा इति तृप्तिः भवतः भवतु इत्येव अहं तथा न कृतवती। इदानीं भवन्तं रक्षितवती इति एषा तृप्तिः एव पर्याप्ता मम। मृणालिनीं परिणीय सुखेन जीवतु भवान् इति उक्तवती। मणिकण्ठः तस्यै कृतज्ञताः समर्प्य ततः गत्वा मृणालिन्या मिलितवान्। राजा चन्द्रकेतुः वीरसेनं पराजितवन्तं तम् अभिनन्दितवान्। मृणालिनी परमानन्देन तम् उद्दिश्य आवयोः विवाहः सम्पन्नः इत्येव। विवाहानन्तरं मम अन्या एका अपेक्षा भवता पूरणीया इति उक्तवती। का सा अपेक्षा इति पृष्टवान् मणिकण्ठः। सा तु तादृशी महती अपेक्षा न। भवतः पराक्रमः धनुर्विद्यानैपुण्यं च असाधारणम्। भवान् प्रतिवेशिराज्यानि जित्वा चक्रवर्ती भवेत्, तदा एव अहं महाराज्ञी इति गौरवं प्राप्तुं शक्ष्यामि इति उक्तवती मृणालिनी। अनुक्षणं मणिकण्ठः उच्चध्वनिना, क्षम्यतां राज्ञी, अहं भवतीं न परिणेष्यामि इत्युक्त्वा ततः शीघ्रं निर्गतवान्। वेतालः एवं कथां समाप्य, राजन्, अन्तिमक्षणे मणिकण्ठस्य व्यवहारः विचित्रः इव भासते खलु। उद्याने यदा मृणालिनी सखीभिः सह विहरन्ती आसीत् तदा सः स्वयं प्रत्यक्षः भूत्वा मां परिणयतु इति तां प्रार्थितवान् आसीत्। तदर्थं सः गन्धर्वराजस्य पुत्र्याः अनुरागम् अपि निराकृतवान्। तेन कारणेन राज्ञः शापम् अपि प्राप्तवान् सः। असाधारणरूपवती भवती इति मृणालिनीम् उक्त्वा तां परिणेतुं सिद्धः अपि आसीत् सः। एवं सति अन्तिमक्षणे भवतीं न परिणेष्यामि इत्युक्त्वा किमर्थं सः प्रतिगतवान्? एषा वञ्चना न वा? अथवा गन्धर्वराजस्य शापात् तस्य यथा मन्त्रशक्तिः नष्टा तथैव विवेकः विवेचनाशक्तिश्चापि नष्टा जाता किम्? एतां सन्देहानां समाधानं यदि भवान् जानन् अपि न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इत्युक्तवान्। तदा त्रिविक्रमः, युवराज्ञ्याः मृणालिन्याः कृते मणिकण्ठः बहुविधान् त्यागान् कृतवान्। यदि सः तां वञ्चयितुम् अचिन्तयिष्यत् तर्हि सः तादृशं त्यागं कर्तुं सिद्धः न अभविष्यत्। तां परिणेतुं सः युद्धे स्वप्राणान् एव पणीकृतवान् आसीत्। रक्षितवतीं कान्तिमतीमपि निराकृतवान् सः। किन्तु विवाहाङ्गीकारकालः यदा आगतः तदा मृणालिनी, प्रतिवेशिराज्यानि जेतव्यानि, तदा एव अहं महाराज्ञी भूत्वा सर्वेषां गौरवं प्राप्तुं शक्ष्यामि इति उक्तवती। स्वार्थिनः एव प्रतिवेशिराज्यानाम् उपरि विना कारणम् आक्रमणं कृत्वा रक्तपातं कृत्वा चक्रवर्तित्वं प्राप्तुम् इच्छन्ति, न अन्ये। अतः एव मणिकण्ठः कान्तिमत्याः त्यागबुद्धिं
मृणालिन्याः स्वार्थबुद्धिं च ज्ञात्वा मृणालिन्याः परिणयं निराकृतवान् इति उक्तवान्। एवं वदतः राज्ञः मौनभङ्गः यदा जातः तदा एव शवान्तर्गतः वेतालः अदृश्यः सन् वृक्षारोहणं कृतवान्।